रहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिम् आदधति भारती कवेर्जयति। पूर्व दिवसे प्रत्यनीकालंकारः विचारितः। अद्य अलंकारद्वयं विचारणीयं वर्तते। अलंकारस्य नामद्वयम् अस्ति मीलितम् एकावली च। तत्र मीलितालंकारस्य लक्षणं कृतं वर्तते। समेन लक्ष्मणा वस्तु वस्तुना यन्निगुह्यते निजेनागन्तुना वापि तन्मीलितमिति स्मृतम्। अत्र केनचित् कस्यचित् वस्तुनः निगूहनं भवति, प्रच्छादनं भवति। केनचित् वस्तुना किंचित निगूह्यते। तर्हि केन निगूह्यते तर्हि उच्यते लक्ष्मणा। लक्ष्म शब्दस्य अत्र अर्थः वर्तते लक्षणम्। लक्ष्यते अनेन इति लक्षणम्। येन कश्चित् पदार्थः ज्ञायते, अनुमीयते वा तत् लक्षणं लक्ष्म वा अत्र कथितम्। यथा कस्यचित् नेत्राभ्याम् अश्रूणि पतन्ति, एवं पतन्ति अश्रूणि लक्षणानि वक्तुं शक्यन्ते। यतो हि पतद्भिः अश्रुभिः शोकरूपः भावः अनुमीयते। यस्य नेत्राभ्याम् अश्रूणि पतन्ति तस्मिन् तस्य अंतःकरणे आत्मनि वा शोकः अनुमीयते। तो शोकः लक्ष्यते, ज्ञाप्यते अनेन इति लक्षणम्। अश्रु शोकस्य लक्षणं वर्तते। एवं ज्ञापकः पदार्थः अत्र लक्ष्म शब्देन लक्षण शब्देन च अभिहितः अस्ति। तर्हि लक्ष्मणा लक्षण रूपेण वस्तुना वस्तु निगुह्यते। कीदृशेन लक्ष्मणा तो समेन लक्ष्मणा। यथा अश्रु अस्ति, अश्रु हर्षादपि भवति,
आनंदातिरेकादपि अश्रुपातः भवति, शोकादपि भवति। एवं अश्रु हर्षस्य शोकस्य च समानं लक्षणं वर्तते, समानं ज्ञापकं वर्तते। अतः नेत्राभ्यां निष्पतता अश्रुणा निश्चयेन एतत् ज्ञातुं न शक्यते यत् अस्य रुदतः आत्मनि शोको वर्तते अथवा आनंदः वर्तते। तत्र निश्चयाय प्रमाणान्तरं किमपि अन्यदपि अपेक्षितं भवति। यदा ज्ञायते अनेन अपूर्वं किमपि धनं प्राप्तं, तदा तद्ज्ञानेन हर्षस्यैव ज्ञानं भविष्यति। यदि तु अस्य इष्टस्य नाशः जातः इति यदा ज्ञायते, तदा शोकस्य अनुमितिः भवति। सामान्येन तु अश्रु कंपादयः ये सन्ति ते शोक हर्षादीनां लक्ष्माणि भवन्ति। तो अत्र उच्यते समेन लक्ष्मणा। यत् लक्ष्म समं भवति, तुल्यं भवति, द्वयोः भावयोः, द्वयोः कारणयोः कारणद्वयजन्यत्वं यस्मिन् भवति, अथवा अनेक कारणजन्यत्वं यस्मिन् भवति, तादृशं लक्षणं लक्ष्म समम उच्यते। तो समेन लक्ष्मणा वस्तुना यत समान लक्षण रूपम वस्तु वर्तते, तेन यत किंचित वस्तु निगूह्यते तत् निगूहनम मीलितम इति स्मृतम। पुनः लक्ष्मणा इत्यस्य अन्यदपि विशेषणं दीयते। तत्र ज्ञापकं वस्तु कदाचित् स्वाभाविकं भवति, स्वभावजन्यं भवति, स्वभावजं भवति। कदाचित् तु आगंतुकं भवति, उपाधिजन्यं भवति। यथा अग्नौ उष्णत्वं यद् वर्तते, तो उष्णगुणः अग्नेः निजः स्वभावः अस्ति, निजं लक्ष्मयस्ति। यत्र उष्णता अनुभूयते तत्र अग्निः अनुमीयते। अग्नेः उष्णता निजः धर्मः, निजं लक्ष्म, निजं लक्षणम् अस्ति। किंतु जले
यदि उष्णता अनुभूयते तर्हि जलगत उष्णगुणः औपाधिकः वर्तते। उपाधि अस्ति अग्निः, तो अग्नि संबंधात, अग्नि संयोगात जले उष्णस्पर्शस्य अनुभवः भवति। तर्हि जलगतः यः उष्णगुणः स उष्णगुणः औपाधिकः, वह्नि रूपः यः उपाधिः वर्तते ततः आगतः अस्ति। तो उपाधेः आगतः औपाधिकः अस्ति। वह्नि उपाधि वर्तते, यतो हि वह्निः उप समीपे स्वसंबंधे स्वसंयुक्ते जले स्वकीयम उष्णगुणम आसमन्तात् दधाति। अतः उपाधिः अस्ति वह्निः। एवं लक्षणम लक्ष्म ज्ञापकम वा यद्वस्तु भवति तद्वस्तु यदि कारणद्वयजन्यं भवेत् तर्हि तत्र समत्वं भवति, कारणद्वयजन्यत्वं यत्र भवति। एवं तद्वस्तु ज्ञापकं लक्षण रूपं वस्तु निजमपि भवति, स्वभावः अपि भवति, एवं आगन्तु अपि भवति, औपाधिकम् अपि भवति। एवं अत्र लक्षणस्य निष्कर्षः सम्पन्नः भवति यत् समेन कारणद्वय जन्येन निजेन स्वाभाविकेन आगन्तुना औपाधिकेन वापि लक्ष्मणा लक्षण रूपेण ज्ञापक रूपेण वस्तुना पदार्थेन यत् वस्तु निगूह्यते, यद् वस्तु कर्मकं निगूहनं प्रच्छादनम् अस्ति, तत् निगूहनम् एव संवरणम् एव गुहु संवरणे इति धातुः। तर्हि तथा विधेन वस्तुना लक्षण रूपेण वस्तुना कस्यचित् वस्तुनः निगूहनं तत् मीलितम् इति नाम्ना अलंकारः भवति। मीलितं नाम तत्र पिहितं भवति। वास्तवं किंचित यत् वस्तु वर्तते तत् तत्र आच्छादितं भवति, न प्रतीयते। यथा चक्षुषि निमीलिते अन्यत् किमपि न दृश्यते। एतदेव वृत्तौ प्रतिपाद्यते। सहजम् आगन्तुकं वा किमपि साधारणं वर्तते यत् लक्षणं, तद्द्वारेण यत् किंचित् वस्तु केनचित् वस्तुस्थित्यैव
बलीयस्तया वस्तुतः स्थितत्वात् बलीयस्तया तिरोधीयते तत् मीलितम् इति द्विधा स्मरन्ति। अत्र संव्रीयमाणं यत् वस्तु भवति तत् दुर्बलं भवति। संवरकम् आच्छादकम् यद् वस्तु भवति, आच्छादकं यत् लक्षणं रूपं वस्तु भवति तत् प्रबलं भवति। एवं प्रबलेन समेन स्वाभाविकेन वा औपाधिकेन वा लक्ष्मणा वस्तुना लक्षण रूपेण वस्तुना कस्यचित् वस्तुनः आच्छादनं निगूहनं मीलितालंकारः वर्तते। एवं सहजेन लक्षणेन निगूहनं भवति, आगन्तुकेन च लक्षणेन निगूहनं संवरणम् आच्छादनं वा भवति। अतः द्विविधं भवति मीलितं, मीलितालंकारस्य एवं द्वौ भेदौ भवतः। स्वाभाविकेन तथा विधेन वस्तुना निगूहन रूपं मीलितं, आगन्तुकेन वस्तुना वस्तुरूपस्य कस्य अर्थस्य कस्यचित् अर्थस्य निगूहनम् इति द्विविधं भवति। तर्हि क्रमेण उदाहरणम् अग्रे दीयते। क्रमेण उदाहरणं तत्र पद्यं वर्तते। अपाङ्गतरले दृशौ मधुरवक्रवर्णागिरः विलासभरमन्थरा गतिरतीव कान्तं मुखम् इति स्फुरितमङ्गके मृगदृशः स्वतोऽपि लीलया तदत्र न मदोदयः कृतपदोऽपि संलक्ष्यते। अत्र कस्याश्चित् नायिकायाः वर्णनं वर्तते। तत्र मृगदृशः, मृगस्य दृशौ इव दृशौ यस्याः सा मृगदृक् तस्याः मृगनयनायाः नायिकायाः अंगके अनुकंपनीये कोमले अंगे क प्रत्ययः अनुकंपायां कोमलत्वेन तद्भंगुरं न भवेत्, अतः अनुकंपा विषयः। अथवा प्रशस्तम अंगम, तो मृगदिशः अंगके स्वतः लीलया स्फुरितं वर्तते। स्वतः स्वयमेव स्फुरितं चेष्टितं भवति, चेष्टा वर्तते। किं किम् अस्ति, तो तस्याः मृगदृशः दृशौ स्वभावतः स्वतः एव अपाङ्गतरले, अपाङ्गः उच्यते नेत्रयोः प्रान्तः कोणः। अतः नेत्र प्रान्ते अस्याः दृशौ तरले चंचले अस्तः नयनयोः प्रांत भागे चांचल्यं वर्तते, अर्थात नयनयोः
कोण भागे चांचल्यम वर्तते अर्थात कटाक्षम करोति नायिका नयन कोणे न निरीक्षते यदा कटाक्ष क्रियते तिर्यक दृश्यते। तो दृशौ अपांग तरले स्तः तस्याः गिरः याः बाण्यः सन्ति वचनानि सन्ति तो कीदृश्यः सन्ति तो मधुर वक्र वर्णाः मधुराः माधुर्य गुण पूर्णाः माधुर्य व्यंजक वर्णयुताः यथा अंगम भंगम इत्यादयः ये शब्दाः लता कुंजम गुंजन मदवदलि पुंजन प्रबलयन इत्यादि रूपेण तो मधुराः एवं च वक्राः वक्रोक्ति पूर्णाः। वक्र शब्दस्य अर्थः चमत्कारिणी उक्ति भवति यस्मिन् वचने अर्थः साक्षात् न उच्यते गूढ़ः अर्थः यत्र भवति यथा केनचित् उक्तं तव नाम किं वर्तते तो एतत्तु सरलतया पृच्छ्यते यदि उच्यते तव नाम्नि कानि पुण्यवन्ती अक्षराणि समायान्ति तदा एतत् श्रवणेन आनन्दः भवति श्रोतुः अयं मां प्रशंसति अहम् अतीव पुण्यातिशयवान् अतएव मन्नाम्नि समायातानि अक्षराणि पुण्यानि सन्ति। तेवं मधुराः वक्राः वक्रोक्तिपूर्णाश्च वक्रोक्तेः समर्पकाः गूढ़ार्थाः वर्णाः अक्षराणि यासु सन्ति तादृशः गिरः सन्ति। अर्थात ऐसा नायिका मधुरम वक्रम गूढ़ार्थम च वदति एतादृशं वचनं प्रयुङ्क्ते। पुनः अस्याः गतिः वर्तते विलासभर मंथरा। विलासस्य यः भरः अतिशयः तेन मंथरा मंदा गतिः वर्तते ऐसा नितंबिनी वर्तते। ऐसा सविलासं मंदम मंदम चलति। एवं अस्याः मुखम अतीव कांतं वर्तते। मुखे अतिशयिता कांतिः सौंदर्यं विराजते। ईदृशम् अस्याः दृगादिषु यंगेषु या दृगादि रूपे यंग के स्फुरितं वर्तते स्वाभाविकं वर्तते। किंतु सा नायिका यदा मद्यं सेवते सुरां पिबति तदा सुरायाः अपि प्रभावः भवति। मदजन्यः हर्षः भवति। मदः यः वर्तते स मदस्य उदयः तत्र नायिकायां भवति यदा सा सुरां गृह्णाति। तो मदोदयः यः वर्तते मदस्य उदयः स कृतपदः अस्ति। कृतं पदम जेन पदम स्थापितं क्वचित् अर्थात यत् प्रबलं भवति तत् प्रबलः भवति कश्चन स एव क्वचित् गत्वा स्वकीयं पदम् अंगदवत् स्थापयति। एवं दृढ़ः इत्यस्य अर्थः रूढ़ः इत्यस्य अर्थः तो रूढ़ः अपि दृढ़ः अपि मदोदयः यः वर्तते
अस्यां नायिकायां स मदोदयः कृतपदः अपि अतिशयं प्राप्तः अपि रूढः अपि अत्र न संलक्ष्यते। अत्र सम्यक् मदोदयः यः वर्तते स न सम्यक् रूपेण ज्ञातुं शक्यते। मदोदयः यदा भवति सुराजन्यः हर्षः मदसेवनजन्यः हर्षः नशा भवति तदापि नयनयोः तरलता भवति, चंचलता भवति। मधुरम मद्यपः किमपि मधुरम वदति, वक्रम असंगतम यत् किमपि वदति। एवं मद्यपः अपि सविलासं मंदमंदं च चलति, मंदा मंथरा गति भवति। मदसेवनेन तस्य अपि मद्यपस्य मद्यपायाः वा मुखम् अतीव कान्तं रक्तवर्णम् एवं भवति। तर्हि दृगादिषु तारल्यादयः चंचलतादयः ये पदार्थाः सन्ति ते मदजन्याः अपि भवितुम् अर्हन्ति, किन्तु तस्यां नायिकायां स्वभावजन्याः लीलाजन्याः सन्ति। यतो हि यौवनं नायिकायां वर्तते, अतः यौवने ईदृशी स्थितिः भवति। तो स्वाभाविकाः अत्र दृगादिषु विद्यमानाः चंचलतादयः ये पदार्थाः सन्ति ते मदस्यापि कार्याणि भवन्ति, एवं लीलायाः अपि कार्याणि सन्ति, स्वाभाविकानि सन्ति। यौवनकाले एतानि स्वभावतः भवन्ति। एवं दृगादिषु तारल्यादयः चंचलतादयः ये पदार्थाः सन्ति ते लक्ष्मानि सन्ति, लक्षणानि सन्ति। तैः लक्षणैः अस्यां नायिकायां मदोदयः अपि ज्ञातुं शक्यते। एवं च लीलास् सविलासः यौवनं यौवनजन्यः हर्षः इत्यपि ज्ञातुं शक्यते। किन्तु अत्र स्वाभाविकाः स्वभावजाः ये दृक्तारल्यादयः सन्ति एतैः मदोदयस्य निगूहनं भवति। यतो हि यदा कदाचित् एषा नायिका मद्यं सेवते तदापि न ज्ञातुं शक्यते, दृक्तारल्यादिभिः ज्ञातुं न शक्यते यत् एषा नायिका मद्यं पीतवती। यतो हि दृक्तारल्यादयः तस्याः स्वभावजाः पदार्थाः स्वभावजानि तत्र लिंगानि सन्ति। एवं निरन्तरं वर्तमानत्वेन दृक्तारल्यादयः ये सन्ति स्वभाव तत्र स्वभाव जन्यत्वं वर्तते। अतः स्वभावेन सदा एते दृक्तारल्यादयः नायिकायां सन्ति। अतः एते
प्रबलाः सन्ति। तदपेक्षया मदजन्याः ये दृक्तारल्यादयः सन्ति ते कदाचित् भवन्ति। मने कदाचित् नायिका यदा सेवते तत्र दृक्तारल्यादयः मदेनापि जन्यन्ते मदेनापि जायन्ते, किन्तु तेषां मदजन्यानां दृक्तारल्यादीनां कदाचन एव संभवः। दृक्तारल्यादिषु मद्यजन्यत्वं कादाचित्कं भवति, कदाचन भवति, किन्तु स्वभावजत्वेन दृक्तारल्यादयः मद्यसेवनस्य अभावेपि भवन्ति। अतः दीर्घकालव्यापित्वेन स्वभावजाः ये दृक्तारल्यादयः सन्ति तैः दृक्तारल्यादिभिः अत्र मदोदयः यः वर्तते स न संलक्ष्यते, स निगूह्यते, स प्रच्छाद्यते। और दृक्तारल्यादयः ये सन्ति ते समानि लिंगानि सन्ति। मदस्यापि लिंगानि सन्ति एवं स्वभावस्यापि लिंगानि सन्ति, यौवनस्य लीलायापि लिंगानि सन्ति। अतः साधारणं वर्तते दृक्तारल्यादिकम्। एवं साधारणेन स्वाभाविकेन नयनतारल्यादिना नयनचाञ्चल्यादिना लक्ष्मणा लक्षणेन वस्तुना अत्र मदोदयः यः वर्तते कदाचित् रूढः अपि अतिशयितः अपि मदोदयः संलक्षितः न भवति, तस्य निगूहनं भवति। तदेव वृत्तौ प्रतिपाद्यते। अत्र दृक्तरलतादिकम् अंगस्य लिंगम दृगादिरूपस्य अंगस्य लिंगम यदृक्तरलतादिकं वर्तते, दृक्चाञ्चल्यादिकं वर्तते, नयनचाञ्चल्यादिकं वर्तते, तत्स्वाभाविकम् और साधारणं च वर्तते। यतो हि मदोदयेनापि तत्रापि एतस्य दर्शनात् मदोदयः यदा भवति, मदस्य उदयः भवति, मद्यसेवनेन मदस्य यदा उदयः भवति तदापि तत्रापि एतस्य दृक्तारलतादिकस्य दर्शनं भवति। एवं अत्र स्वाभाविकेन दृक्तारल्यादिना लक्ष्मणा मदोदयः यः वर्तते स निगूह्यते। सर्वे जानन्ति यत् एतस्याः तु स्वभावः एव वर्तते, दृक्तारल्यादिकं स्वभावजं वर्तते, स्वभावजन्यं वर्तते। अतः एषा न मदं सेवितवती इति सर्वे प्रतीयन्ति, जानन्ति इति अभिप्रायः वर्तते। एवं स्वाभाविकेन प्रबलेन समेन दृक्तारल्यादि रूपेण लक्षणेन वस्तुना अत्र मदोदयस्य निगूहनं वर्तते। दृक्तारल्यादीनि अत्र मदोदयं लक्षयितुं न पारयन्ति। यद्यपि तत्र मदोदयजन्यत्वम् अपि संभवति, किन्तु मदोदयजन्यत्वं तत्र स्वभावजन्यत्वेन अभिभूतं वर्तते।
अतः न लक्ष्यते। अग्रे द्वितीयं मीलितम् उदाहरति यत्र आगंतुकेन समेन लक्ष्मणा कस्यचित् वस्तुनः निगूहनं भवति। तो ये कंदरासु निवसन्ति सदा हिमाद्रेः त्वत्पात संकित धियः विवशाद्विशस्ते अप्यंगमुत्पुलकमुद्वहतां सकंपं तेषामहो बत भियां न बुधोऽप्यभिज्ञः। अत्र उच्यते यत् कश्चन राजा स्तूयते, स्तूयमानं राजानं प्रति कवि कथयति कि हे राजन, तव शत्रवः ते द्विषः, तव शत्रवः विवशाः सन्ति। विवशाः ते शत्रवः कुत्र वसन्ति? तो हिमाद्रेः कंदरासु, हिमालयस्य कंदरासु निवसन्ति। यतो हि त्वद् भयं वर्तते तेषां, त्वत्तः ते बिभ्यति, अतः त्वत्तः आत्मानं गोपयितुम् एते हिमालयस्य कंदरासु प्रच्छन्नाः सन्तः स्वकीयं जीवनं यापयन्ति। त्वत्पात संकित धियः, तवजः पातः आगमनं तेन त्वत्पातेन संकिता वर्तते, शंकाग्रस्ता वर्तते। धीः बुद्धिः अंतःकरणं येषां ते विवशाः अनन्योपायाः उपायरहिताः ते तव ये द्विषः ये शत्रवः हिमाद्रेः हिमालयस्य कंदरासु गुहासु निवसन्ति, तेषां तव द्विषां याः भियः सन्ति, भयानि सन्ति, तेषां भियाम् अभिज्ञः ज्ञाता बुधोपि न भवति। यह आत्मानं बुधं मन्यते, अहं बुधः अस्मि, बुद्धिमान् अस्मि, सोपि तेषां तव शत्रूणां भयं ज्ञातुं न प्रभवति। अहो आश्चर्यं वर्तते, यद्यपि ते शत्रवः तव शत्रवः भीताः सन्ति, हिमाद्रेः कंदरासु वसन्ति, तथापि भयं केनचित् बुधेनापि अनुमातुं न शक्यते यत् एते बुधाः सन्ति। तर्हि तेषाम् अहो आश्चर्यस्य विषयः वर्तते यत् बुधः अपि तेषां भियां भयानाम् अभिज्ञः न भवति। केषां तेषां? तो अंगम उद्वहताम, ये अंगानि धारयन्ति, स्वकीयानि करचरणादीनि अंगानि ये निरंतरं धारयन्ति,
उद्वहताम, अंगम उद्वहताम। कथम उद्वहताम तर्हि उच्यते, कीदृशम अंगम तर्हि उच्यते उत्पुलकम। उद्गताः सन्ति, उत्थिताः सन्ति, पुलकाः रोमानि यस्मिन् तादृशम उत्पुलकम अपि अंगम। तो उत्पुलकम पुनः कीदृशम सकंपम, कंपेन सह वर्तते अथवा कंपैः सह वर्तते यत् अंगम तत्सकंपम तेन सहेति सूत्रेण, तेन सहेति तुल्ययोगे इति सूत्रेण बहुव्रीहि। तर्हि कंपैः सहितम उत्पुलकम रोमांचितम अंगम उद्वहताम धारयताम तेषां तव शत्रूणां ये शत्रवः त्वद् भयेन हिमालयस्य कंदरासु निवसन्ति तेषां भियां ज्ञाता बुधः अपि न भवति। अत्र उक्तम हिमालयस्य कंदरासु ये शत्रवः राजानः, पराजिताः राजानः निवसन्ति तेषाम् अंगेषु रोमांचः वर्तते, कंपश्च वर्तते। तो रोमांचः कंपः जः वर्तते स शैत्यवशादपि भवति। हिमालयस्य कंदरासु शैत्यं वर्तते, ते विवशाः सन्ति, अनुपायाः सन्ति, तेषां पार्श्वे वस्त्राणि न सन्ति। एवं रोमांचे कंपे च शैत्यजन्यत्वं वर्तते। शैत्यादपि रोमांच कंपादयः भवन्ति। एवं यदा भयं भवति तब भयेनापि शरीरे रोमांचः भवति, शरीरं कंपते, शरीरे कंपः भवति। एवं रोमांचे कंपे च शैत्यजन्यत्वम् अपि वर्तते, भयजन्यत्वम् अपि वर्तते। एवं भयस्य कार्यत्वं शैत्यस्य चापि कार्यत्वं रोमांचकंपेषु वर्तते। अत्र शैत्यस्य एतावत् आधिक्यं वर्तते हिमालये, येन एतद् ज्ञातुं न शक्यते, अनुमातुं न शक्यते यत् एतेषु शत्रुभूतराजसु रोमांचकंपादयः ये सन्ति ते शैत्यजन्याः सन्ति अथवा भयजन्याः सन्ति। तो भयजन्यत्वं न अनुमातुं शक्यते। भयजन्यत्वेन एते रोमांचकंपादयः सन्ति इति वक्तुं न शक्यते, यतो हि शैत्यस्य प्राबल्यं वर्तते। भीतः भवेत् कश्चित् अथवा अभीतः, यः कश्चनपि हिमालये वसति, तत्रापि हिमालय कंदरासु निवसति, तत्र शैत्यजन्य रोमांचकंपादयः दृश्यन्ते।
एवं शैत्यस्य अत्र प्राबल्यं वर्तते। अत्र शैत्यं भयं च आगंतुकं वस्तु वर्तते। शैत्य संबंधेनैव शैत्यं यत्र रोमांचादयः जाताः राजसु रोमांचकंपादयः ये ते जायन्ते जाताः ते स्वभावजन्याः न सन्ति अपितु शैत्यजन्याः सन्ति। औपाधिकाः तत्र सन्ति। शैत्यजन्यत्वं वर्तते रोमांचकंपादिषु। एवमेव भयं सर्वदा न भवति। भयं कदाचित् कारणवशात् भवति तर्हि भयजन्यत्वम् अपि यदा भवति रोमांचकंपादिषु तदा तेषाम् आगन्तुकत्वम् एव वर्तते, औपाधिकत्वम् एव वर्तते। एवम् अत्र शैत्यजन्यत्वं रोमांचकंपादिषु बलीयत्वेन भाति। तेन अत्र भयस्य ज्ञानं न भवति, भयम् आच्छादितम् अत्र भवति। ते राजानः तथा सन्ति, तान् कश्चित् यदि पश्यति तदा जानाति अरे एतेषु रोमाञ्चः कंपश्च भवति शैत्यजन्यः भवति। एवं बलीयसा शैत्यजन्य रोमांच कंपरूपेण आगंतुकेन लक्ष्मणा अत्र भयस्य कृतपदस्य अपि रूढस्यापि भयस्य निगूहनं भवति, आच्छादनं भवति। अतः अत्र वर्तते द्वितीयः मीलितालंकारः वर्तते। अत्र लिख्यते अत्र तु सामर्थ्यात् अवसितस्य शैत्यस्य। सामर्थ्यात् अर्थात हिमालयस्य कंदरासु यह निवासः वर्तते शत्रूणां, स निवासः एव सामर्थ्यं वर्तते। तेन हिमाद्री कंदरा निवास रूपेण सामर्थ्येन अवसितं भवति, निश्चितं भवति अत्र शैत्यं। तर्हि सामर्थ्यात् हिमालय कंदरासु निवास रूपात् सामर्थ्यात् अवसितस्य शैत्यस्य आगंतुकत्वात्। तो आगंतुकम् एतत् शैत्यं वर्तते। वस्तुतः हिमाद्रौ वर्तते शैत्यं, किंतु हिमाद्री संयोगात् तच्छैत्यम् अत्र शत्रुषु अपि वर्तते। यथा अग्निसंपर्कात् जलेपि उष्णता आयाति, एवं हिमाद्रिगतं यत् शैत्यं वर्तते तत् हिमाद्री संयोगेन शैत्यम् अत्र राजसु आयातम्। तो सामर्थ्यात् अवसितस्य शैत्यस्य आगंतुकत्वात् औपाधिकत्वात् हिमाद्री रूपः यह उपाधिः तस्मात् आगतत्वात् तत्प्रभवयोः। तस्मात् प्रभवः, तस्मात् ये यौ प्रभवतः,
रोमांच कंपौ यौ प्रभवतः भवतः तयोः अपि कंपपुलकयोः कंपपुलक रूप लक्षणे ये अस्तः तयोरपि तादरूप्यं वर्तते। तादरूप्यम अर्थात तद्रूपता वर्तते। शैत्यस्य तु आगंतुकत्वम् अस्त्येव। अतः आगंतुक शैत्यजन्यत्वात् रोमांचपुलकयोः अपि कंपपुलकयोः अपि तादरूप्यम् अस्ति, अर्थात आगंतुकत्वम् अत्र साध्यम्। एवं कंपपुलकौ यौ वर्तेते अत्र आगंतुकत्वम् अर्थात औपाधिकत्वम् साक्षात् नास्ति, अपितु उपाधिभूत शैत्यजन्यत्वम् अस्ति। तस्मात् कारणात् कंपपुलकयोः यह औपाधिकत्वम् तादरूप्यम् विराजते। एवं सामर्थ्यात् अवसितस्य शैत्यस्य आगंतुकत्वात् एव तत्प्रभवयोः तज्जन्ययोः कंपपुलकयोः अपि तादरूप्यं वर्तते, आगंतुकत्वं वर्तते, औपाधिकत्वं वर्तते। पुनश्च कंप रोमांचयोः कंपपुलकयोः समानतापि वर्तते। यतोहि कंपपुलकयोः भयजन्यत्वम् अपि भवति। यदा भयं भवति तदापि कंपः भवति शरीरे। एवं रोमाणि अंचितानि उत्थितानि भवन्ति। एवं भयजन्यत्वेन शैत्यजन्यत्वेन च कंपपुलकयोः अत्र समानत्वं वर्तते। समानं लिंगं वर्तते। भयस्य शैत्यस्य च समानं लिंगं समानं लक्षणं वर्तते। कंपपुलक रूपं वस्तु। एवं अत्र साक्षात् भयकंपयोः साक्षात् पुलककंपयोः अत्र आगंतुकत्वं नास्ति, अपितु आगंतुकजन्यत्वात् शैत्यरूपागंतुकजन्यत्वात् आगंतुकत्वं वर्तते। शैत्यं हि उपाधिरूपात् हिमाद्रेः शत्रुभूतेषु राजसु समायातम्। एवं समानता च भयेष्वपि तयोः उपलक्षितत्वात् भयेषु अपि हि तयोः कंपपुलकयोः उपलक्षितत्वं ज्ञातत्वं भवति। एवं अत्र शैत्यजन्यत्वम् एव बलीयत्वेन प्रबलत्वेन भयकंपयोः प्रतीयते। अतः अत्र बलीयोभ्यां कंपपुलकाभ्यां उक्त दिशा आगंतुकाभ्यां औपाधिकाभ्यां लक्षण रूपाभ्यां वस्तु रूपाभ्यां भयस्य अत्र निगूहनं वर्तते। कंपपुलकयोः भयजन्यत्वं यत् वर्तते तत् निगूहितं भवति, निगूढं भवति, संवृतं भवति। पुलककंपयोः यत् भयजन्यत्वं वर्तते तद् भयजन्यत्वम् उत्कटेन
शैत्यजन्यत्वेन अत्र संवृतं वर्तते, तस्मात् कारणात् शैत्यजन्यत्वमेव उत्कटतया भयपुलकयोः प्रतीयते। तस्मात् कारणात् एते राजानः शैत्यजन्य रोमांचकंपवन्तः सन्ति, न तु भयजन्य रोमांच कंपवन्तः सन्ति इति प्रतीतिः भवति तत्रत्यानां विचरताम् अथवा यस्य कस्यापि एतादृशी प्रतीति। आसीत् सौलंकारः एकावली नामा वर्तते, किंतु कालः अवसितः, अतः एतद् विषये एकावली विषये अपरस्मिन् दिने प्रतिपादयिष्यते। अद्य केवलः एक एव अलंकारः प्रतिपादितः। तर्हि एवं निष्कर्षतः वक्तुं शक्यते, आगन्तुकेन स्वाभाविकेन आगन्तुकेन वा केनचित् समानेन पदार्थेन लक्षणभूतेन ज्ञापकेन पदार्थेन बलीयस्तया कस्यचित् अन्यस्य वस्तुनः निगूहनं वर्तते। मीलिता अलंकारः अस्ति। एवं भयजन्य रोमांचकंपयोः एवं च शैत्यजन्य रोमांचकंपयोः अतिसाम्यं भवति। अतिसाम्य कारणात् भयजन्यत्वे सत्यपि रोमांचकंपौ स्वकारणभूतं भयं ज्ञापयितुं न प्रभवन्ति, न प्रभवतः। भयकंपौ यद्यपि भयजन्योऽपि भवतः, भयजन्यत्वम् अपि भवति, किन्तु तयोः स्वकारण भय ज्ञापकत्वं न भवति। एवमेव अस्य लक्षणस्य अभिप्रायं गृहीत्वा रसगंगाधरे अन्यथा अयम् अलंकारः लक्षितः स्फुटम् उपलभ्यमानस्य कस्यचिद् वस्तुनः लिंगैः अतिसाम्यात् भिन्नत्वेन अगृह्यमानानां वस्त्वन्तरलिंगानां स्वकारणाननुमापकत्वं मीलितं वर्तते। अतिसाम्यवशात् कानिचित् लिंगानि स्वकारणम् अनुमापयितुं न शक्नुवन्ति। एवं अननुमापकत्वमेव निर्बल लक्षणभूतेषु कारणेषु अर्थेषु मीलितं वर्तते। एवं अद्य मीलितालंकारः विचारितः। अद्य एतावदेव।